ॐ श्री परमात्मने नमः अथ चतुर्दशोऽध्यायः गुणत्रयविभागयोगः श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गता इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागता सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्मा तस्मिन् गर्भं ददाम्यहं सम्भव सर्वभूतानां ततो भवति भारता सर्वयोनिशुकौन्तेय मूर्तय सम्भवन्ति या तासां ब्रह्म महद्योनि अहं बीज प्रदः पिता सत्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहि तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेण चानगा रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्नि कौन्तेय कर्मसङ्गेण देहिनां तमस्त्वज्ञानजम् मोहनं सर्वदेहिनां प्रमादालस्य निद्राभि तन्निबध्नाति भारता सत्त्वं सुखे सञ्जयति रजः कर्मणि भारता ज्ञानमारुत्यतु तम प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारता रजस्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युता लोभः प्रवृत्तिरारम्भ कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतश्रभा अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरुनन्दना यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत तदोत्तमिविदां लोका प्रतिपद्यते रजसि प्रलयं गात्वा कर्म कर्मसङ्गिषु जायते तदा प्रलिनस्तमसि मूढयो निषु जायते कर्मण सुकृतस्याः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् अज्ञारं तमसः सत्वा संजायते ज्ञानम् रजसो लोभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसा जगन्यगुणवृत्तिष्ठ अधो गच्छन्ति तामसा नान्यम् गुणेभ्यकर्तारम् यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोधि गच्छति गुणानेतान त्रीन् देही देह समुद्भवान् जन्म मृत्युजरा दुःखै विमुक्तो मृतमश्नुते कैलिङ्गै गुणानेतान् अतितो भवति प्रभो किमाचारः कथं चैतान् तेन वर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डवा न द्वेष्टि संप्रवृत्तानि न निवृत्तानि कांक्षती उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इति योऽवतिष्ठति निङ्गते समदुःख सुखस्वस्थ समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीर तुल्यनिन्दात्मसंस्तुती मानावमानयोस्तुल्य तुल्यो मित्रारिपक्षयो सर्वारम्भपरित्यागी गुणातीत मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतिक्येतान् ब्रह्मभूययकल्पते, कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः हरि ओम्